35th दशकं नीतः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुभेः कायम् उच्चैः क्षिप्त्वा अङ्गुष्ठेन भूयो लुलुविथयुगपते पत्रिणा सप्तसाला हत्वा सुग्रीव घातोद्यतम् अतुलबलं वालिनं व्याजवृत्या वर्षावेलाम् अनैषीः विरहतरलितः त्वं मतङ्गाश्रमान्ते सुग्रीवेण अनुजोक्तया सभयम् अभियता व्यूहितां वाहिनीं तां तीक्षाणां वीक्ष्य दिक्षु द्रुतमथ दयिता मार्गणायावनम्रां सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रयासैः त्वत्वाताकर्णनोद्यत् गरुदुरुजव सम्पाति वाक्य प्रोत्तीर्णार्णोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानम् अक्षक्षपणचणरणः सोढबन्धो दशास्यं दृष्ट्वा प्लिष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वं सुग्रीवाङ्गदादिप्रबल कपिचमू चक्रविक्रान्तभूमि चक्रो अभिक्रम्य पारे जलधि निशिचरेन्द्र अनुजाश्रीयमाणः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थ्यरोष प्रास्ता आग्नेयास्त्र तेजस्त्र स दुदधिगिरा लब्धवान् मध्यमार्गम् कीशैः आशान्तरोपा हृतगिरिनिकरैः सेतुमाधाप्ययातो यातूनीम् आमर्द्यदंष्ट्रा नखशिखरिशिला सालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रचेत्रा वेगान् नागास्त्रबद्धः पतगपतिगरून् मारुतैः मोचितो भूः सौमित्रीः तु अत्र शक्ति प्रहृतगलदसुः वातज आनीतशैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसुति श्लाघिनं मेघनादं मायाक्षोभेषु वैभीषणवचनहृत स्तम्भनः कुम्भकर्णं सम्प्राप्तं कम्पितोर्वीतलम् अखिलचमू भक्षिणं व्यक्षिणोः त्वं गृह्णन् जम्भारि सम्प्रेषितरथ कवचौ रावणेनाभियुध्य ब्रह्मास्त्रेण अस्य भिन्दन् गलततिम् अबलाम् अग्निशुद्धां प्रगृह्ण देवश्रेणी वरोञ्जीवित समरमृतैः अक्षतैः ऋक्षसङ्गैः लङ्घाभर्त्रा च साकं निजनगरमगाः सप्रियः पुष्पकेण प्रीतो दिव्याभिषेकैः आयुतसमधिकान्
वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीम् अभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्थयः शूत्रपाशं तावत् वाल्मीकिगेः कृतवसतिः उपासूत सीतासुतौ ते वाल्मीकेः त्वत्सुतोद्गापित मधुरकृते राज्ञया यज्ञवाटे सीतां त्वयि आप्तुकामे क्षितिम् अविशदसौ त्वं च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्न निःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् सोऽयं मर्त्यावतारः तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्तिः निरागास्त्वयि जनमपि भवेत् कामधर्मार्तिसक्त्या नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रियाचक्रपाणे सत्वं सत्वैकमूर्ते पवनपुरपते व्याधुनु व्याधितापान् 36th दशकम् अत्रेः पुत्रतया पुरा त्वम् अनसूययां हि दत्ताभिधोः जातशिष्य निबन्धतन्द्रितमनाः स्वस्थश्चरङ्कान्तया दृष्टो भक्ततमेन हेहय महीपालेन तस्मै वरा अष्टैश्वर्यं मुखान् प्रदाय ददिथ स्वेनैव चान्ते वधम् सत्यं कर्तुम् अथार्जुनस्य च वरं तत्शक्तिमात्रानदं ब्रह्मद्वेषी तदाखिलं नृपकुलं हन्तुं च भूमेर्भरं सञ्जातो जमदग्नितो भृगुकुले त्वत्रेणुकायां हरे रामो नाम तदात्मजेषु अवरजः पित्रोरधाः सम्मदम् लब्धाम्नायगणः चतुर्दशवयाः गन्धर्वराजे मनाः आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञादिगसोदरैः समाम् इम चित्वात शान्तात् पितुः तेषां जीवनयोगमापितवरं माता च ते दाद्वरा पित्रा मातृमुदे स्तवा हृतवयत् धेनोः निजताश्रमात् प्रस्थाय अथ भृगोर्गिरा हिमगिरा वाराध्य गौरीपतिं लब्ध्वा तत्परशुं तद् उक्तदनुजच्छेदि माहास्त्रादेकं प्राप्तो मित्रम् अथा कृतवृणमुनिं प्राप्य गमः स्व आश्रमम् आखेटोपगतार्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गां क्रेतुं सचिवं न्ययुङ्क्तकुधिया तेनापि रुन्धमुने प्राणक्षेप सरोष गोहतचमु चक्रेण वत्सो हृतः
शक्रो जीवित तातवाक्यचलित क्रोधात् सख्या समं बिभ्रद्यात् महोदरोपनिहितं चापं कुठारं शरा आरूढः सह वाहयन्त्रकरथं माहिष्मतीम् आविश वाग्भिः वत्सम् अदाशुषि क्षितिपतौ सम्प्रास्तुताः सङ्गरम् पुत्राणाम् अयुतेन सप्तदशभिः चाक्षौहिणीभिः सेनानीभिः अनेकमित्रनिवहैः व्याजृम्भिता योधनः सद्यः त्वत्ककुठार बाणविदलं निःशेष सैन्योत्करो भीतिप्रधृत नष्टशिष्टतनयः त्वाम् आपतत् हेहयः लीलावारितनर्मदा जलवलङ्केशगर्वापहः श्रीमद्बाहुसहस्रमुक्त बहुशस्त्रास्त्रं निरुन्धामुं चक्रे त्वयि अथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं चित सर्वदोषम् अवधीः सोगात्परं ते पदम् भूयो मर्षित हेहयात्मजगणैः ताते हते रेणुकाः आघ्नानां हृदयं निरीक्ष्य बहुशो घोरां प्रतिज्ञां वह ध्यानानितरथायुधः त्वमकृता विप्रद्रुहः क्षत्रियान् दिक्चक्रेषु कुठारयन् शिशिखयन् निक्षत्रियां मेदिनीं तातो जीवनकृन् नृपालककुलं त्रिसप्त कृत्वो जयाः सन्तर्प्याथ समन्तपञ्चक महारक्तौ हृदौघे पितॄन् यज्ञेक्ष्मामपि काश्यपादिषु दिशा साल्वेन युध्यन् पुनः कृष्णो अमुं निहनिष्यति इति शमितो युद्धान् कुमारैर्भवान् यस्य अस्त्राणि महेन्द्र भूभृति तपः तल्वन् पुनर्मज्जिताः गोकर्णावधि सागरेण धरणिं दृष्ट्वार्थितः तापसैः ध्यातेश्वास धृतानलास्त्रचकितं सिन्धुं श्रुवक्षेपणात्